संस्कृतछात्राः स्युः, संस्कृतशिक्षकाः स्युः, अन्ये वा स्युः, प्रथमम् अस्माभिः सम्यक् संस्कृतज्ञानं प्राप्तव्यं। छात्रेषु निवेदनमस्ति, छात्रदशायां सर्वं विस्मृत्य यावत् शक्यं तावत् अध्ययनं करणीयम्। अन्यत् सर्वं विस्मृत्य शिक्षकाः सन्ति चेत् तान् निवेदयामि, वयं वास्तविकरूपेण उत्तमाः शिक्षकाः भवेम। उत्तमाः शिक्षकाः किं कुर्वन्ति इति चेत् यत् पाठयन्ति तद् सम्यक् ज्ञात्वा पाठयन्ति। उत्तमः शिक्षकः स्वयं अज्ञात्वा न पाठयति। अतः शिक्षकेण सर्वेणापि पाठनात् पूर्वं सम्यक् पूर्वसज्जता करणीया। उत्तमस्य शिक्षकस्य लक्षणं तदस्ति। सम्यक् पूर्वसज्जतां कृत्वा गत्वा कक्षायां पाठनं सः कुर्यात्। तदकृत्वा तस्मिन् क्षणे यत् स्फुरति तस्य एव पाठनं सः करोति चेत् छात्राणां विषये तेन अन्याय्यम् आचरितं भवति। शिक्षकाः उत्तमाः शिक्षकाः भवेयुः। पुनः कार्यकर्तारः, कार्यकर्तॄन् उद्दिश्य वदामि, वयं वदामः वयं संस्कृतस्य सेवां कुर्मः। एतद् कदाचित् महत् वचनं भवति। अहं सर्वदापि वदामि, अहं संस्कृतस्य सेवां करोमि, सर्वं परित्यज्य करोमि, तथा किमपि नास्त्येव। वस्तुतः स्वस्य विकासार्थम् अहं यत्किञ्चित् करोमि। अहं यद्यद् कृतवान् एतत् सर्वमपि एकया दृष्ट्या अहं स्वस्य निमित्तमेव कृतवान्। परार्थं बहुत्यागं कृत्वा कृतवान् इत्यादि भवन्तः आदरेण वदन्ति, तथा किमपि नास्ति। अहम् अस्मिन् कार्ये सन्तोषं प्राप्तवान्, आनन्दं प्राप्तवान्, धन्यतां प्राप्तवान्। अतः स्वसन्तोषार्थम् अहम् एतत् कार्यं कुर्वन् अस्मि। एतेन संस्कृतस्यापि काचित् सेवा कृता भवति इत्यस्ति चेत् तद् मम भाग्यम्। अतः अहं संस्कृतस्य उद्धारार्थं प्रयत्नं करोमि, सेवां करोमि इत्यादि चिन्तनम् अकृत्वा कर्तव्यबुद्ध्या वयं यदि संस्कृतकार्यं कुर्याम तर्हि धन्याः भवेम। एतद् अवश्यं करणीयम्। अतः सर्वेषु कार्यकर्तृषु निवेदनं, वयं सर्वेपि स्वकर्तव्यबुद्ध्या संस्कृतकार्यं कुर्याम। एतत् यदि वयं न कुर्याम तर्हि के अन्ये कुर्युः? अस्माभिरेव इदं करणीयमस्ति। कर्तव्यबुद्ध्या अस्माभिः संस्कृतकार्यं करणीयम्। एतदेव मम निवेदनमस्ति। संस्कृतशिक्षणक्षेत्रे कृतप्रयत्नाः इत्युक्ते सेवावृत्ति शिक्षणं, शिबिरोत्तरप्रयोगाः एवं शिक्षकलोकान् उद्दिश्य किञ्चित् वदति चेत् उत्तमम्। भवता यदुक्तं तत् सत्यमेव। अहं कस्मिन्नपि स्तरे शिक्षकरूपेण नियुक्तः नाभवम्। अतः प्राथमिकविद्यालये वा, माध्यमिकविद्यालये वा, महाविद्यालये वा कुत्रापि अहं तादृशशिक्षणं न दत्तवान्। शिक्षकः नासम् एव। किन्तु बहुभिः प्रकारैः बहूनां शिक्षणस्य अवसराः मया प्राप्ताः। बहूनां शिक्षकाणां प्रशिक्षणं कृतं, व्याख्यातॄणां प्रशिक्षणं कृतं, बहूनां शिक्षणस्य अवसरः लब्धः। एतेन अहं चिन्तयामि किमिति चेत्, शिक्षकत्वम् इति यदस्ति एतद् अत्यन्तं महत्त्वपूर्णं भवति। शिक्षकः सर्वदापि स्वस्य कार्यस्य गौरवं यदस्ति तद् न विस्मरेत्। तेन प्राथमिकविद्यालयस्तरे पाठ्यमानं भवतु,
माध्यमिकविद्यालयस्तरे अथवा अग्रिमस्तरे यत्र कुत्रापि सः पाठनं करोतु, पाठनस्य गौरवं तेन न विस्मर्तव्यं. पाठनम् इति यदस्ति एतदेकम् अत्यन्तं पुण्यदायकं महत्कार्यं. यः छात्रः विवेकरहितः भवति, ज्ञानरहितः भवति, तस्य शिरसि ज्ञानस्य उत्पादनमस्ति किल, ज्ञानस्य विकसनमस्ति. एतदेकं महत्कार्यमस्ति. तं संस्कृतशिक्षकेषु सर्वदा एतत् निवेदनं कर्तुम् इच्छामि. भवन्तः कस्मिन्नपि स्तरे पाठयन्तु नाम, किन्तु भवद्भिः छात्राणां मनसि संस्कृतस्य विषये प्रीतिः उत्पादनीया. छात्राः किमर्थं संस्कृतं पठेयुः? केवलं परीक्षासु अधिकान् अङ्कान् स्वीकर्तुम् एतदेकं साधनम् इति मत्वा संस्कृतं गृह्णन्ति वा? कदाचित् तेन उद्देशेन आगतवन्तः स्युः नाम, किन्तु तादृशानामपि बालानां मनसि संस्कृतविषये रुचिनिर्माणं करणीयं, संस्कृतविषये प्रीतिनिर्माणं करणीयम्. अग्रे ते बालाः यत्र कुत्रापि गच्छेयुः, यत्किमपि पठेयुः, अस्माकं समीपम् आगताः सर्वेपि बालाः अग्रे संस्कृतमेव पठेयुः इति अस्माभिः अपेक्षापि न करणीया. तद् न शक्यमपि. तान् उद्दिश्य एवं भावनां निर्मातुं शक्नुमः. भवतां भाविनि काले क्षेत्रं यत्किमपि अन्यद् भवतु, तेन सह संस्कृतमपि वयं नयेम. संस्कृतात् किञ्चित् स्वीकृत्य अस्माकं जीवनं समृद्धं कुर्याम. जीवनस्य अन्तपर्यन्तमपि संस्कृतम् अस्माभिः सह भवेत्, तादृशं चिन्तनं तेषां भवेत्. तथा प्रीतिं वयम् उत्पादयामः चेत् वयं संस्कृतशिक्षकाः स्मः यत् तत् सार्थकम् इति अहं चिन्तयामि.